दशावतारस्तोत्रम् नामस्मरणादन्योपायं न हि पश्यामो भवतरणे रामहरे कृष्णहरे तव नाम वदामि सदा नृहरे वेदोद्धारविचारमते सोमकदानवसंहरणे ीनाकारशरीरनमो हरिभक्तं ते परिपालय मन्थानाचलधारणहेतोदेवासुरपरिपालनमो कूर्माकारशरीरनमो हरिभक्तं ते परिपालय भूचोरकहरपुण्यमते क्रीडोद्धृतभूदेशहरे क्रोडाकारशरीर नमो हरिभक्तं ते परिपालय माम् हिरण्यकशिपुच्छेदनहेतो प्रह्लादाभयधारणहेतो नरसिंहाच्युतरूप नमो हरिभक्तं ते परिपालय मा बलिमदभञ्जनविततमते पादोद्वयकृतलोककृते वटुपटुवेषमनोग्नमो हरिभक्तं ते परिपालय मा क्षितिपतिवंशसम्भवमूर्ते क्षितिपतिरक्षाक्षतमूर्ते भृगुपतिरामवरेण्य नमो हरिभक्तं ते परिपालय माम् सीतावल्लभदाशरथे दशरथनन्दनलोकगुरु रावणमर्दन राम नमो हरिभक्तं ते परिपालय मा कृष्णानन्तकृपा जलधे कंसारे कम कमलेशहरे काळियमर्दनकृष्णनमो हरिभक्तं ते परिपालय त्रिपुरसतीमानविहरणात्रिपुरविजयमार्गणरूप शुद्धज्ञानविबुद्ध नमो हरिभक्तं ते परिपालय मा शिष्टजनावणदोष्टहर खगतु रगोत्तमवाहन ते कल्किरूपपरिपालनमो हरिभक्तम् ते परिपालय माम् नाम स्मरणा धन्योपायम् नहि पश्यामो भवतरणे राम हरे कृष्णहरे तव नाम वदामि सदा नृहरे राम हरे कृष्णहरे तव नाम वदामि सदा इति दशावतारस्तोत्रम्